धनुर्मीनादिदेवेश देवतानां महागुरो ब्रह्मजात समुत्तिष्ठ पुत्रपीठो भशान्तये इन्द्रादिदेव बहुमानित पुत्रकार आचार्यवर्य जगतां श्रितकल्पपूज तारापते सकल सन्नुतधी प्रभाव श्रीदीश्पति ग्रह जनावन सुप्रभातम् पद्मासनस्त कनकांबर दीन बंधो भक्तार्तिहार सुखकारक नीतिकर्ता वाक्रूप भेद सुविकासक पंडितेज्य श्रीदीश्वति ग्रह जनावन सुप्रभातम् धनुर्मीनादिदेवेश देवतानां महागुरो ब्रह्मजात समुत्तिष्ठ पुत्रपीठो भशान्तये इन्द्रादिदेव बहुमानित पुत्रकार आचार्यवर्य जगतां श्रितकल्पपूज तारापते सकल सन्नुतधी प्रभाव श्रीदीश्वति ग्रह जनावन सुप्रभातम् पद्मासनस्त कनकांबर दीन बंधो भक्तार्तिहार सुखकारक नीतिकर्ता वाक्रूप भेद सुविकासक पंडितेज्य श्रीदीश्वति ग्रह जनावन सुप्रभातम् धनुर्मीनादिदेवेश देवतानां महागुरो ब्रह्मजात समुत्तिष्ट पुत्रपीठो भशान्तये इन्द्रादिदेव बहुमानित पुत्रकार आचार्यवर्य जगतां श्रितकल्पपूज तारापते सकल सन्नुतधी प्रभाव श्रीदीश्वति ग्रह जनावन सुप्रभातम् पद्मासनस्त कनकांबर दीन बंधो भक्तार्तिहार सुखकारक नीतिकर्ता वाक्रूप भेद सुविकासक पंडितेज्य श्रीदीश्वति ग्रह जनावन सुप्रभातम् धनुर्मीनादिदेवेश देवतानां महागुरो ब्रह्मजात समुत्तिष्ठ पुत्रपीठो भशान्तये इन्द्रादिदेव बहुमानित पुत्रकार आचार्यवर्य जगतां श्रितकल्पपूज तारापते सकल सन्नुतधी प्रभाव श्रीदीश्वति ग्रह जनावन सुप्रभातम् पद्मासनस्त कनकांबर दीन बंधो भक्तार्तिहार सुखकारक नीतिकर्ता
वाक्रूपभेद सुविकासक पण्डितेज्य श्रीदीश्वदिग्रह जनावन सुप्रभातम्। धनुर्मीनादिदेवेश देवतानां महागुरो ब्रह्मजातः समुत्तिष्ठ पुत्रपीठोपशान्तये इन्द्रादिदेव बहुमानित पुत्रकार आचार्यवर्य जगतां श्रुतकल्पपूज तारापते सकल सन्नुतधी प्रभाव श्रीदीश्वतिग्रह जनावन सुप्रभातम्। पद्मासनस्त कनकांबर दीन बंधो भक्तातिहार सुखकारक नीतिकर्ता वाक्रूपभेद सुविकासक पण्डितेज्य श्रीदीश्वदिग्रह जनावन सुप्रभातम्। धनुर्मीनादिदेवेश देवतानां महागुरो ब्रह्मजातः समुत्तिष्ठ पुत्रपीठोपशान्तये इन्द्रादिदेव बहुमानित पुत्रकार आचार्यवर्य जगतां श्रुतकल्पपूज तारापते सकल सन्नुतधी प्रभाव श्रीदीश्वतिग्रह जनावन सुप्रभातम्। पद्मासनस्त कनकांबर दीन बंधो भक्तातिहार सुखकारक नीतिकर्ता वाक्रूपभेद सुविकासक पण्डितेज्य श्रीदीश्वदिग्रह जनावन सुप्रभातम्। धनुर्मीनादिदेवेश देवतानां महागुरो ब्रह्मजातः समुत्तिष्ठ पुत्रपीठोपशान्तये इन्द्रादिदेव बहुमानित पुत्रकार आचार्यवर्य जगतां श्रुतकल्पपूज तारापते सकल सन्नुतधी प्रभाव श्रीदीश्वतिग्रह जनावन सुप्रभातम्। पद्मासनस्त कनकांबर दीन बंधो भक्तातिहार सुखकारक नीतिकर्ता वाक्रूपभेद सुविकासक पण्डितेज्य श्रीदीश्वदिग्रह जनावन सुप्रभातम्। धनुर्मीनादिदेवेश देवतानां महागुरो ब्रह्मजातः समुत्तिष्ठ पुत्रपीठोपशान्तये इन्द्रादिदेव बहुमानित पुत्रकार आचार्य
आर्यवर्य जगतां श्रुतकल्प पूज तारापते सकल सन्नुतधि प्रभाव श्रीदीष्पति ग्रह जनावन सुप्रभातम् पद्मासनस्त कनकांबर दीन बंधो भक्तातिहार सुखकारक नीति कर्ता वाक्रूप भेद सुविकासक पंडितेज्य श्रीदीश्वति ग्रह जनावन सुप्रभातम् धनुर्मीनादिदेवेश देवतानां महागुरो ब्रह्मजात समुत्तिष्ठ पुत्रपीठोपशान्तये इन्द्रादिदेव बहुमानित पुत्रकार आचार्यवर्य जगतां श्रुतकल्प पूज तारापते सकल सन्नुतधि प्रभाव श्रीदीष्पति ग्रह जनावन सुप्रभातम् पद्मासनस्त कनकांबर दीन बंधो भक्तातिहार सुखकारक नीति कर्ता वाक्रूप भेद सुविकासक पंडितेज्य श्रीदीश्वति ग्रह जनावन सुप्रभातम् तथा वाकलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्यादिगद्यं सुपद्यं करोति मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् क्षमामण्डले भूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् यशो मे गतं दिक्षु दानप्रतापा जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् न
भोगे न योगे न बावाजीराजौ न कांता मुखे नैव वित्तेषु चित्तम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वा स्वस्य गेहे न कार्ये न देहे मनो वर्तते मे त्वनर्घे मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेत् वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम् गुरोरुक्तवाक्ये मनो यस्य लग्नम् गुरोरुक्तवाक्ये मनो यस्य लग्नम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्र पौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्यादिगद्यं सुपद्यं करोति मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् क्षमामण्डले भूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् यशो मे गतं दिक्षु दानप्रतापा जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् न भोगे न योगे न बावाजीराजौ न कान्ता मुखे नैव वित्तेषु चित्तम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वा स्वस्य गेहे न कार्ये न देहे मनो वर्तते मे त्वनर्घे मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेत् वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम् गुरो
वाक्ये मनो यस्य लग्नम् गुरोरुक्त वाक्ये मनो यस्य लग्नम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्यादिगद्यं सुपद्यं करोति मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् क्षमामण्डले भूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् यशो मे गतं दिक्षु दानप्रतापा जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् न योगे न वाजिराजौ न कान्ता मुखे नैव वित्तेषु चित्तम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् अरण्ये न वा स्वस्य गेहे न कार्ये न देहे मनो वर्तते मे त्वनर्घे मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभे त्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम् गुरोरुक्तवाक्ये मनो यस्य लग्नम् गुरोरुक्तवाक्ये मनो यस्य लग्नम् सुरूपं तथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्
वेदो मुखे शास्त्र विद्या कवित्यादि गद्यं सुपद्यं करोति। मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः। मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। क्षमामण्डले भूप भूपालवृन्दैः सदा सेवितं यस्य पादारविन्दम्। मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। यशो मे गतं दिक्षु दानप्रतापा जगद्वस्तु सर्वं करे यत्प्रसादात्। मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। न भोगे न योगे न बावाजिराजौ न कान्तामुखे नैव वित्तेषु चित्तम्। मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। अरण्येन वा स्वस्य गेहे न कार्ये न देहे मनो वर्तते मे त्वनर्घ्ये। मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। गुरोरष्टकं यः पठेत् पुण्यदेही यतिर्भूपतिर्ब्रह्मचारी च गेही। लभेत् वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम्। गुरोरुक्तवाक्ये मनो यस्य लग्नम्। गुरोरुक्तवाक्ये मनो यस्य लग्नम्। शरीरं सुरूपं तथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यम्। मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातम्। मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। षडङ्गादिवेदो मुखे शास्त्र विद्या कवित्यादि गद्यं सुपद्यं करोति। मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः। मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। क्षमामण्डले भूप भूपालवृन्दैः सदा सेवितं यस्य पादारविन्दम्। मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्।
यशो मे गतम दिक्षु दान प्रताप जगत्वस्तु सर्वं करे यत् प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् भोगे न योगे न बावाजिराजौ न कांता मुखे नैव वित्तेषु चित्तम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् अरण्ये न वा स्वस्य गेहे न कार्ये न देहे मनो वर्तते मे त्वनर्घे मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभे त्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम् गुरोरुक्तवाक्ये मनो यस्य लग्नम् गुरोरुक्तवाक्ये मनो यस्य लग्नम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्र पौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्यादिगद्यं सुपद्यं करोति मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् मण्डले भूप भूपालवृन्दैः सदा सेवितं यस्य पादारविन्दम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् यशो मे गतं दिक्षु दान प्रताप जगत्वस्तु सर्वं करे यत् प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् न भोगे न योगे न बावाजिराजौ न कांता मुखे नैव वित्तेषु चित्तम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् अरण्ये न वा स्वस्य गेहे न कार्ये न देहे मनो वर्तते मे त्वनर्घे मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्
अष्टकं यः पठेत् पुण्यदेही यतिर्भूपतिर्ब्रह्मचारी च गेही लभेत् वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम् गुरोरुक्तवाक्ये मनो यस्य लग्नम् गुरोरुक्तवाक्ये मनो यस्य लग्नम्
प्रचोदयात्।